अस्याम ईपीजी संस्कृत पाठशालायां भवतां समेषां स्वागतम। मम नाम डॉक्टर सुंदर नारायण झा, श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य वेद विभागे सहायकाचार्य पदे कार्यरतोऽस्मि। अस्यां पाठशालायाम् अद्य ऋग्वैदिक सूक्तम् अधिकृत्य पाठः भविष्यति। तत्र विशेषरूपेण नासदीय सूक्तम् अधिकृत्य पाठः भविष्यति। अस्माकम् अद्यतनीयः विषयः यथा पूर्वोक्तं नासदीय सूक्तम् इति। आदौ प्रस्तावना, तदनन्तरं नासदीय सूक्तस्य परिचयः, तदनन्तरं नासदीय सूक्ते दार्शनिक तथ्यानां प्रकाशनं, नासदीय सूक्ते साध्यदेवैः ये वादाः उत्थापिताः तेषाम् अत्र प्रस्तुतीकरणं, तत्र 10 वादाः विशेषरूपेण प्रस्तोष्यन्ते। इदानीं प्रस्तावना प्रस्तूयते। समस्त विश्व वाङ्मये वेदस्य स्थानं महत्वपूर्णमस्ति। वेदाः 4 सन्ति। तेषु 4 वेदेषु ऋग्वेदस्य स्थानम् अतीव महत्वपूर्णम्। ऋग्वेद इति शब्देन ऋक् इत्यस्य बोधो भवति। ऋक् किम् इति प्रश्नः जायते। तदुच्यते यत् ऋच्यते स्तूयते यया सा ऋक्। यया ऋचा देवतानां स्तुतिः विधीयते सा ऋक् इत्युच्यते। तासां ऋचां समूहः यत्र वर्तते तादृशः वेदः ऋग्वेद इत्युच्यते। तात्पर्यमिदमस्ति यद् ऋग्वेदे देवतानां स्तुति प्रधानानां मंत्राणां संकलनमस्ति। ऋग्वेदे 10 मंडलानि सन्ति। 10 मंडलेषु 28 सूक्तानि सन्ति। तेषु सूक्तेषु नासदीय सूक्तस्य स्थानम् अपि महत्वपूर्णं वर्तते। यतो हि अत्र प्रलयावस्थायाम् अर्थात सर्गारंभात् प्राक् अस्य विश्वमंडलस्य कीदृशी स्थितिः आसीत् तस्मिन् विषये चर्चा अस्मिन् सूक्ते वर्तते। इदानीं नासदीय सूक्तस्य परिचयः महत्वं च प्रस्तूयते। यथा अस्य सूक्तस्य नाम अस्ति नो असत् इति नासत् तदीयं सूक्तं नासदीयम् इति। अत्र साध्यैः देवैः ये वादाः उत्थापिताः सन्ति तेषां चर्चा वर्तते। तस्मिन् विषये एव चिन्तनं वर्तते। यथा आद्ययोः द्वयोः मन्त्रयोः तेषां वादानां परिकल्पना दृश्यते। अन्येषु मन्त्रेषु समस्यानां समाधानं विद्यते। अस्य सूक्तस्य ऋषिः वर्तते प्रजापति। अत्र 7 ऋचः सन्ति। तत्र आद्ययोः मन्त्रयोः यथा पूर्वम् उक्तं यत् 10 वादानां चर्चा वर्तते तस्य प्रस्थापनं क्रियते। ना सदासीन् नो सदासीत् तदानीं नासीद् रजो नो व्योमा परो यत् किमा बरीवः कुहकस्य शर्मन् अंभः किमासीत् गहनं गभीरम् न मृत्युरासीत् अमृतं न तर्हि न रात्र्या अन्न आसीत् प्रकेतः। अत्र न सदासीत् नो सदासीत् तदानीं तदानीम् इति कथनेन तस्मिन् काले इति बोधो जायते। तस्मिन् काले कथनस्य कः अभिप्रायः? तदुच्यते यत् सर्गारंभात् पूर्वं प्रलयावस्थायां यदा किमपि नासीत् तदानीं कीदृशी आसीत् स्थितिः अस्य विश्वस्य इत्यस्मिन् विषये साध्यदेवाः चिन्तयन्ति। अत्र प्रश्नः पुनः समुद्यते यत् ते साध्यदेवाः के सन्ति, तेषां संख्या का अस्ति। अमरकोशकारेण उक्तं यद् 12 साध्याः देवाः सन्ति। ब्राह्मण ग्रंथेषु 36 साध्याः देवाः उक्ताः। ऋग्वैदिक पुरुष सूक्ते
षोडशतमे मंत्रे उक्तमस्ति यत्र पूर्वे साध्याः सन्ति देवाः, यत्र पूर्वे साध्याः देवाः सन्ति। साध्याः देवाः इत्यस्य प्रयोगः पुरुषसूक्ते वर्तते। ते साध्याः देवाः के? अमरकोशकारेण गणदेवतारूपेण साध्यादेवतानां पाठः कृतः। आदित्य विश्व वसवस्तुसिता भास्वरादिलाः महाराजिक साध्याश्च रुद्राश्च गणदेवताः। एते गणदेवताः सन्ति। एतासु गणदेवतासु साध्यादेवतानामपि चर्चा वर्तते। तेषां क्वचित् 12 संख्या उक्ता, क्वचित् 37 संख्या उक्ता। ते एव देवाः साध्याः विश्वसृजः अपि उच्यन्ते ब्राह्मण ग्रन्थेषु। विश्वसृजः प्रथमे 17 मासत इति ब्राह्मण ग्रन्थेषु उद्धरणं मिलति। तदनुसारं विश्वस्य सर्जकाः ये देवाः ते देवाः विश्वसृजः तो एव साध्या देवाः सन्ति इत्यपि बुध्यते एव। ते साध्या देवाः तदानीं यदा प्रलयावस्था आसीत् तदानीं न किमपि दृष्ट्वा चिन्तितवन्तः यत् तदानीं किम् आसीत् किं च नासीत् इति। तस्मिन् विषये पठ्यते न सदासीन् नो सदासीत् तदानीं। तदानीम् इत्युक्ते प्रलयावस्थायां न असत् आसीत् न च सत् आसीत्। न सदासीन् नो सदासीत् तदानीम् इति कथनेन एकस्य वादस्य दर्शनं जायते। सद् सद्वादः। नासीद् रजो नो व्योमा परो यत् इति मंत्रेण नासीद् रजः रजः इति कथनेन रजः अपि नासीत् इत्यनेन रजो वादस्य उत्पत्तिः जायते। व्योमा परो यत् व्योम अपरः रजः इति कथनेन भूलोकाद् उपरि अंतरिक्षलोकस्य बोधो जायते। अंतरिक्षात् उपरि व्योम वर्तते। व्योम इति आकाश नाम। तदनुसृत्य आकाशोऽपि तदानीं नासीत् इति कथनम् अत्र वर्तते यत् व्योमः नासीत्। अपरः व्योमात् परः अपि यत्किमपि लोकः वर्तते यत्किमपि स्थानं वर्तते तदपि स्थानं नासीत् इति। अतः एव अपरवादः इति चतुर्थः वादः सञ्जातः। इदानीं मन्त्रस्य उत्तरार्धः अस्ति किमावरीवः कुहकस्य शर्मन्। आवरीवः इति कथनेन आवरणस्य बोधः भवति। अस्य विश्वस्य आवरणं किम् आसीत्? आवरणम् इत्युक्ते आच्छादकम्। आच्छादकं किम् आसीत्? तदपि नासीत् किमपि। अतः एव किमावरीवः कुहकस्य शर्मन्। कः वक्तुं शक्नोति यत् तस्य आवरणं किमासीत्? अम्भः किमासीत् गहनं गभीरं यत् अम्भः गभीरं आपः इदानीम् अस्माभिः दृश्यमानाः सन्ति। समुद्रे अगाध जलानि भवन्ति। अम्भः किमासीत् गहनं गभीरं तत् अम्भः कियत् गभीरम् आसीत् कियत् गहनम् आसीत् इत्यपि किमपि वक्तुं न शक्यते स्म यतोहि तस्यापि बोधो न भवति स्म। न मृत्युरासीत् अमृतं न तर्हि। तदानीं न मृत्युः आसीत् न च अमृतम् आसीत्। अनेन अमृत मृत्युवादस्य दर्शनं भवति। न मृत्युः आसीत् न च अमरत्वम् आसीत्। न मृत्युरासीत् अमृतं न तर्हि। न रात्र्या अह्न आसीत् प्रकेतः। न रात्रिः आसीत् न च अह्नम् आसीत्। अह्नम् इति द्युरित्यह्नो नाम ध्येयम् इति यास्केन उक्तम्। दिनस्य वाचकः अह्न। दिनमपि नासीत् रात्रिरपि नासीत्। यदि दिनं नासीत् रात्रिः नासीत् वयं जानीमः यत् दिनस्य ज्ञानं सूर्योदयानन्तरं यदा दिनं भवति
तदा अस्माभिः ज्ञायते यद् दिनं जातम् इत्यनेन स्पष्टं भवति यत् सूर्यः एव दिनस्य उत्पत्तिकारकः कारणरूपः। यदि सूर्यो न भवति तर्हि दिनं न भवति। विषयेऽस्मिन् उक्तं कोशकारेण अमरसिंहेन मेघाच्छन्नः दुर्दिनम्। यस्मिन् दिने मेघाच्छन्नं स्यात् आकाशमण्डले मेघा एव सन्ति सूर्यो न दृश्यते तद्दिनं दिनं न दुर्दिनम् उक्तम्। मेघाच्छन्ने हि दुर्दिनम्। कथनस्याभिप्रायोऽयं वर्तते यत् तदानीं प्रलयावस्थायां न सूर्यः आसीत् न च चन्द्रः। रात्रौ चन्द्रः दृश्यते दिवा सूर्यः दृश्यते न दिनम् आसीत् न रात्रिरासीत्। अतएव इदं वक्तुं शक्यते यत् तदानीं न सूर्यः आसीत् न च चन्द्रः। सूर्यचन्द्रमसोरभावात् रात्रिदिनयोरपि अभाव आसीत्। अतएव अहोरात्रवादः इति उक्तः। अस्य वादस्य नाम अहोरात्रवादः। न रात्र्या अन्न आसीत् प्रकेतः प्रकेतं सलिलं सर्वमाइदम्। अम्भोवादस्य इदानीं चर्चा जायते। सर्वम् इदं सलिलेन व्याप्तम् आसीत्। सर्वम् इदं जगत् सलिलेन व्याप्तम् आसीत् इत्यनेन इदं वक्तुं शक्यते यद् यदा साध्याः देवाः अस्मिन् विषये सृष्टिविषये चिन्तनशीलाः आसन् तदानीं केवलं जलानि एव आसन्। तेषां दृष्टिसमक्षं जलानि उपस्थितानि आसन्। अतएव अम्भः किमासीत् गहनं गभीरम् इति कथनस्यापि अत्र संपुष्टिः जायते यत् प्रकेतं सलिलं सर्वमाइदम्। सर्वम् इदं सलिलेन अप्रकेतं सलिलेन व्याप्तम् आसीत्। तदानीम् आनीदवातं स्वधया ततेकं तस्माद्धान्यं न परः किञ्चनासो इत्यादिकं कथ्यते। उक्त प्रकारेण अत्र दशवादानां चर्चा जायते। अन्ते च उच्यते इयं विसृष्टिर्यत आबभूव यदि वा दधे यदि वा न यो अस्याध्यक्षः परमे व्योमन् सो अंगवेद यदि वा न वेद। कथनस्याभिप्रायोऽयं वर्तते यत् तदानीं केवलं परमात्मा एवासीत्। सो च परमात्मा शरीरावयवैः विरहितः सूक्ष्मरूपः अदृश्यः अगोचरः आसीत्। परब्रह्म तत्त्वस्य निरूपणं करोति। शुक्लयजुर्वेदस्य 32तमे अध्याये प्रथमे मंत्रे उच्यते तदेवाग्नेस्तदादित्यस्तद्वायुस्तदुचन्द्रमाः तदेव शुक्रं तद्ब्रह्म ता आपः स प्रजापतिः। स एव अग्निः रूपः अस्ति, स एव सूर्यरूपः अस्ति, स एव चन्द्ररूपः अस्ति। अस्मिन् जगति अस्मिन् संसारे यत् अस्माभिः अनुभूयते दृश्यते स्पृश्यते आस्वाद्यते च तत्सर्वं तस्मिन् परमात्मनि व्याप्तमासीत् इत्युच्यते। अतएव यो अस्याध्यक्षः परमे व्योमन् व्योमवादः इत्यनेन उत्पद्यते स परमे व्योम्नि तिष्ठति। परमधाम इत्युच्यते विष्णोः। तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवीव चक्षुरा ततं। तद्विष्णोः परमं धाम अस्ति यत् स अस्य जगतः अध्यक्षः यत्र निवसति। सोऽयम् अध्यक्षः परब्रह्म परमात्मा इत्युच्यते। तेनैव परमात्मना हिरण्यगर्भरूपः ब्रह्म सर्वेषां लोकानाम् उत्पादकः सर्वजगत् उत्पादकः हिरण्मयाण्डभूतः समभवत्। तस्य चर्चा
अग्रिमे सूक्ते भविष्यति इदानीं नासदीय सूक्ते सृष्टितः पूर्वं प्रलयावस्थायां यादृशं स्वरूपम् आसीत् तस्य स्वरूपस्य चर्चा क्रियते। येषां वादानां नामानि अत्र प्रस्तुतानि तेषां विषये संक्षिप्तः परिचयः प्रस्तूयते। यथा सर्वप्रथमम् उक्तं सदसद्वादः इति। सदसद्वादः सत् च असत् च सदसत्, तस्य यः वादः स सदसद्वादः। सत् किमस्ति? याज्ञवल्क्येन उक्तं सत्पथ ब्राह्मणे नाम रूपे सत्यम, यस्य नाम अस्ति रूपम च अस्ति तत् सत्यम, यस्य नाम नास्ति रूपम चापि नास्ति तत् सत्यम नास्ति, तत् असत्यम। तत् अधिकृत्य अत्र उच्यते न सदासीन् नो सदासीत् तदानीं। यतो हि यस्य शरीरेन्द्रियावयवाः न सन्ति ते तो दृश्यन्ते न, तेषां दर्शनं न भवति। यदि तेषां दर्शनमेव न भवति तर्हि तेषां विषये किमपि ज्ञानमपि न कर्तुं शक्यते। अतएव उच्यते ते न सन्, न सन् अस्माभिर्न दृश्यते, अतएव नास्ति। यथार्थवादिनः इदानीमपि वर्तन्ते। अद्यतनीयाः ये वैज्ञानिकाः सन्ति ते भौतिकवैज्ञानिकाः सन्ति, पदार्थविज्ञानं जानन्ति। साइंस् इति पदार्थवैज्ञानिकाः, पदार्थज्ञाने तेषां बुद्धिः प्रचलति। पदार्थः दृश्यते, पदार्थस्य स्वरूपं भवति, पदार्थस्य नाम भवति, अतएव तत् सत्यं, नाम रूपे सत्यम् इति याज्ञवल्क्येन पूर्वम् उक्तम्। यस्य नाम नास्ति यस्य च रूपं नास्ति तत् असत्यम्, अतएव असतः सत् अजायत इत्यपि एकः प्रसंगः वेदेषु वर्तते। उपनिषत्स्वपि असद एव सौम्य इदमग्र आसीत्, क्वचित् सदेव सौम्य इदमग्र आसीत्। सत् एव अग्रे आसीत् इत्यपि उच्यते, असत् एव अग्रे आसीत् इत्यपि उच्यते। अनेन बुध्यते यत् सत् असत् उभावपास्ताम् उभावपि नास्ताम्। उभयोः सत्ता आसीत् उभयोः सत्ता नासीत्। अतएव साध्याः देवाः चिन्तयन्ति यत् सत् आसीत् कश्चित् वदति नासीत्, असत् आसीत् कश्चित् वदति नासीत्, अतएव सदसद्वादः समुद्भूतः। तत्र सत् आसीत् न वेति, असत् आसीत् न वेति इत्यस्य चर्चा वर्तते। द्वितीयोऽयं वादः रजोवादः। रजः यथा लोके रजः पदेन धूलकणानां बोधो जायते। पृथिव्याम् उपरि वायुमण्डले धूलकणानां मिश्रणम् एव वर्तते। सूर्यरश्मि प्रतीकाशात् कणिका यत्र दृश्यते अणवस्यतु सा मात्रा, मात्रा च चतुरानि वा, चतुः अन्वात्मिका मात्रा भवति। अणुः सूर्यरश्मि प्रतीकाशात् या कणिका दृश्यते सा अणुः, तत् अणुः उच्यते। गृहच्छिद्रेण यदा सूर्यस्य प्रकाशः गृहे आगच्छति तस्मिन् प्रकाशे अस्माभिः दृश्यते यत् सूक्ष्मं सूक्ष्मं तत्त्वं भ्रमणशीलं दृश्यते, उड्डीयमानम् अस्ति, तत् अणुः। ततोपि सूक्ष्मतमं यद् अस्ति तत् परमाणुः। अणोः शतसो विभागाः क्रियन्ते तर्हि एकोंशः परमाणुरित्युच्यते। परमात्मा इति कथनेन परमाणु इत्यस्य बोधः तु न भवति, परन्तु अस्माकं ज्ञानाय परमाणु इति कथनेन परमात्मनः बोधो जायते इति लोके, न तु वैदिक शास्त्रे। वैदिक शास्त्रे तु परमात्मा ततोपि परम रूपेण अस्ति। इदानीं रजोवादः। यत्र धूलकणाः वर्तन्ते ते लोकाः रजः, रजोलोकाः उक्ताः। ते च भूमौ उपरि वर्तन्ते, अतएव अंतरिक्षलोकाः रजोलोका इत्यनेन ज्ञायन्ते। तेऽपि नासन् तदानीम् अंतरिक्षलोकोऽपि नासीत्, अतएव रजोवादः प्रवृत्तः।
तृतीयोऽयं वादः व्योमवादः। व्योम इति कथनेन आकाशस्य बोधो भवति इति पूर्वमपि उक्तम्। स आकाशः अंतरिक्षात् उपरि भवति, तदपि तदानीं नासीत्, तस्यापि ज्ञानं न भवति स्म। अतएव साध्यैः देवैः व्योमवादस्य परिकल्पना कृता। अनन्तरम् अपरवादः। व्योमात् उपरि यो लोको वर्तते स अपरलोकः। स अपरलोकः नासीत् आसीत् वा इत्यस्मिन् विषये चिन्त्यते। यदि रजोलोकः नासीत्, व्योमलोकः नासीत्, तर्हि अपरलोकः कुतः? अपरो लोकः अपि नासीत्, पृथ्वी अपि नासीत्, किमपि नासीत्। अतएव अपरवादस्य वादरूपेण प्रवृत्तिर्जाता। अनन्तरं ऋषिभिः उक्तं, साध्यैः देवैः उक्तं यद्भोः अम्भः तु दृश्यते, अम्भः अस्ति, प्रकेतं सलिलं सर्वमाइदं तुच्छेनाभ्वपि हितं यदासीत् इत्यादिकं। सर्वम् इदं सलिलेन व्याप्तम् आसीत्। अतएव केचन साध्याः देवाः उक्तवन्तः यत् जलम् आसीत्। अतएव अम्भोवादः प्रचलितः। अम्भोवादानन्तरं न मृत्युरासीत् अमृतं न तर्हि इति कथनेन अमृत मृत्युवादस्य परिकल्पना जाता। यदा केचन जीवाः तदानीम् आसन् एव न, तर्हि केषाञ्चित् मृत्युरपि न भवति। यदि जन्म भवति तर्हि एव मृत्युः, जन्म नास्ति मृत्युः कुतः? अतएव उच्यते यत् तदानीं न मृत्युः आसीत् न च अमृतम् आसीत्। केऽपि जीवाः नासन्, जीवानाम् एव जन्म मृत्युः भवति। तदानीं जीवा आसन् एव न, अतएव मृत्यु अमृतयोः चर्चा एव नासीत्। अतएव अमृत मृत्युवादः प्रवृत्तः। अनन्तरम् अहोरात्रवादः। दिनमपि नासीत् रात्रिरपि नासीत्, यतो हि तदानीं सूर्याचन्द्रादीनाम् उपस्थितिः नासीत्। सूर्यचन्द्रादयो देवाः ये सन्ति ते सन्ति कर्मदेवाः। द्विविधाः देवाः उक्ताः, आजानदेवाः कर्मदेवाश्च। आजानदेवाः ते भवन्ति ये सृष्टि उत्पत्तितः पूर्वं देवतात्वं प्राप्तवन्तः, ते आजानदेवाः। ये च सृष्टि उत्पत्त्यनन्तरं देवत्वं प्राप्तवन्तः, ते कर्मदेवाः। कर्मणे जन्म येषां ते कर्मदेवा। एते सूर्यचन्द्रादयो देवाः कर्मदेवाः सन्ति। दिनस्य बोधः भवेत् एतदर्थं सूर्यस्य उदयो भवति। रात्रेः बोधः भवेत् एतदर्थं चन्द्रः आगच्छति। रात्रिरपि द्विविधा, शुक्ल पक्ष कृष्ण पक्ष रूपेण। कृष्ण पक्षे कृष्णता अधिका भवति। अमावस्या कृष्ण पक्षस्य स्वामी, शुक्ल पक्षस्य स्वामी पूर्णिमा पौर्णमासी। उभयोः पक्षयोः द्वौ स्वामिनौ स्तः। तत्र कृष्ण पक्षे प्रायः रात्रौ कृष्णता अधिका भवति। शुक्ल पक्षे प्रायः रात्रौ प्रकाशः भवति। पूर्णिमायां तु आरात्रिः प्रकाश एव भवति। चन्द्रः आरात्रिः दृश्यते, परन्तु अमावास्यायां चन्द्रः पलमपि न दृश्यते। अतएव सा अमावास्या। सा अमावास्यापि द्विविधा, कुहु सिनिवाली इति नाम्ना बुद्धा, अनुमति राका इति नामद्वयं पूर्णिमायाः अस्ति। अनेन कथनेन इदं सिद्धं भवति यत् तदानीं न दिनमासीत् न च रात्रिः आसीत्। अतएव अहोरात्रवादस्य प्रवृत्तिः तदानीं जाता। इदानीं देवाः तदानीम् आसन् न वा आसन् इत्यस्मिन् विषये चिन्तते।
देवाः द्विविधाः सन्ति इति पूर्वम् उक्तम्। इतरेतर जन्मानो इतरेतर प्रकृतयो भवन्ति इति यास्केन उक्तं दैवतकाण्डे। आत्मने जन्मजेषां ते आजान देवाः, कर्मणे जन्मजेषां ते कर्म देवाः इत्यपि उक्तम्। तर्हि ये देवाः स्वयं उद्भूताः, यथा आपो देवता, वसवो देवता, रुद्रा देवता, एते देवाः। अग्निर्देवता, वातो देवता, सूर्यो देवता, चंद्रमा देवता, एते देवाः। अग्निर्देवता, सूर्यो देवता, चंद्रमा देवता, वसवो देवता, रुद्रा देवता, आदित्या देवता, एते देवाः कर्म देवाः। ये देवाः अस्याः सृष्टेः उत्पत्तितः पूर्वम् आसन्, ते देवाः आजान देवाः। तेऽपि तदानीम् आसन्, नवा आसन् इत्यस्मिन् विषये चिन्त्यते। अतएव दैववादः प्रवृत्तः। तदुच्यते यत् तदानीं हिरण्यगर्भस्य उत्पत्तिः न जाता आसीत्, अतएव हिरण्यगर्भतः पूर्वं न कश्चित् आसीत् इति एकः पक्षः। परन्तु हिरण्यगर्भः यदा अभवत् तत्पूर्वमपि कश्चित् आसीदेव येन हिरण्यगर्भस्योत्पत्तिर्जाता इत्यपि एकः पक्षः वर्तते। अतएव केचन वदन्ति यत् तदानीं प्रलयावस्थायां देवाः आसन्, केचन वदन्ति न आसन्। उभौ अपि पक्षौ अस्माकं समक्षम्। अनन्तरं विश्वकर्म ऋषिः एतेषां वादानां, नववादानां, नवप्रश्नानां समाधानं कुर्वता प्रोक्तम् इयं विसृष्टिर्यत आबभूव यदि वा दधे यदि वा न यो अस्याध्यक्षः परमे व्योमन् सो अंगवेद यदि वा न वेद। इयं विसृष्टिः, इयं सृष्टिः, या दृश्यमाना सृष्टिः अस्ति, यतः आबभूव, यस्मात् स्थानात् उत्पन्ना भूत, तत्स्थान विषये उच्यते इदानीम्। इयं विसृष्टिर्यत आबभूव यदि वा दधे यदि वा नो, तत्स्थानं परमात्मनः परमधाम इत्युच्यते। तस्मिन् परमधामनि अस्याः सृष्टेः मूलस्वरूपं स्थापितं वर्तते। तत एव इयं सृष्टिः समुत्पन्ना भवति, समुत्पद्य च विकासं प्राप्नोति, विकसति। इदानीं शास्त्रकारैरुच्यते यत् अस्मिन् संसारे 84 लक्ष संख्यकाः योनयः सन्ति। एका योनिः मनुष्य योनिः। पश्यामो वयं असंख्याः मनुष्याः अस्मिन् विश्वेस्मिन् सन्ति। एका योनिः मशकस्य, मच्छरिति। मशकाः एकस्य मानवस्य उपरि लक्षकोटि परिमिताः मशकाः भवन्ति। अतएव तेषां का संख्या भविष्यति, को तादृशम् इदं चराचरं जगत् 84 लक्ष योन्यात्मकं वर्तते। तस्मिन् जगति सृष्टेः मूलाधार स्वरूपः स परमात्मा एव आसीत्। अतएव इयं विसृष्टिर्यत आबभूव यदि वा दधे यदि वा न इति उक्तम्। इदानीं पुनः उच्यते यो अस्याध्यक्षः, अस्य जगतः यः अध्यक्षः वर्तते स कुत्र वसति इत्यस्मिन् विषये उच्यते परमे व्योमनि। परमे व्योमनि वसति। परमधाम अस्ति विष्णोः। तस्मिन् विषये उक्तम् अस्ति यजुर्वेदे, तद्विष्णोः परमं पदग्ं सदा पश्यन्ति सूरयः दिवीव चक्षुराततं। विष्णोः तत्परमं धाम अस्ति। तस्मिन् परमे धाम्नि वसन् विष्णुः सर्वमिदं चराचरात्मकं जगत् पश्यति, पालयति, पोषयति च।
विष्णु शब्दस्य निर्मिति ही विस्लि व्याप्तौ धातोः भवति, तेन विष्णु शब्दस्य अर्थः सर्वव्यापकः इति भवति, सर्वत्र विद्यते। अस्मिन् लोके जनाः वदन्ति यत् पत्रे पत्रे देवाः सन्ति, कणिकासु कणेषु देवाः व्याप्ताः सन्ति। अतएव तादृशः व्यापनशीलः देवः कः इति प्रश्ने कृते सति उत्तरम् एकमेव आगच्छति, विष्णुः। यः सर्वव्यापकः सो विष्णुः। तस्य विष्णोः नाभे सकाशात् हिरण्यगर्भस्य उत्पत्तिः जाता इति धर्मशास्त्रादि ग्रन्थेषु प्रतिपादितं, पुराणेषु कल्पितं वर्तते। नाभिजन्माण्डजः पूर्वो निधनः कमलोद्भवः सदानन्दो रजोमूर्तिः सत्यको हंसवाहनः इति ब्रह्मणः नाम। नाभिजन्म अंडजः, नाभिजन्माण्डजः, अंड मध्ये ब्रह्मणः वासः आसीत् इत्यस्मिन् विषये मनुः वदति, तदण्डमभवद्धैमं सहस्रांशु समप्रभं तस्मिन् यज्ञे स्वयं ब्रह्मा सर्वलोकपितामहः। तस्मिन् अंडे ब्रह्मा यज्ञे उत्पन्नः अभवत्। सो अंडः कुत्रासीत्? आपो नारा इति प्रोक्ता, आपो वै नरसूनवः तायदस्यायनं प्रोक्तं तेन नारायणः स्मृतः। विष्णोः अपरं नाम नारायणः। किमर्थं नारायणः तस्य नाम? नारा इति जलनाम। तस्मिन् जले स निवसति, जलमेव गृहम् अस्ति यस्य स नारायणः। नारः अयनं यस्य, अयनं गृहं, नारः जलम्। आपो नारा इति प्रोक्ता। जलमेव अयनं गृहम् अस्ति यस्य स नारायणः। तस्य नारायणस्य नाभेः सकाशात् पद्मं विकसितं। तस्मिन् पद्मनि, तस्मिन् कमले अंडस्य उपस्थितिः अभवत्। तस्मिन् अंडे ब्रह्मा उत्पन्नो भवत्। तेन ब्रह्मणा इदं चराचरं जगत् सृष्टम्। अतः स ब्रह्मा यतः आगतः स विष्णुः आसीत्। स एव विष्णुः परमात्मा इत्युच्यते। तस्य यत् स्थानं तत् परम व्योम, परमं स्थानं, परमं पदम्। सदा पश्यन्ति सूरयः, तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः। सूरयः, अत्र सूरयः इति पदस्य अर्थद्वयं। सूरयः विद्वांसः, सूरयः सूर्यः। सप्तदिशो नाना सूर्याः इति ऋग्वेदे उक्तम्। अनेके सूर्याः सन्ति। एकः सूर्यः अस्माभिः दृश्यते अस्मिन् लोके, परन्तु सप्तदिशो नाना सूर्याः। सप्तदिशः इति कथनेन सप्तलोकस्य बोधो भवति, सप्तब्रह्माण्डस्य बोधो भवति। सप्तसु ब्रह्माण्डेषु नाना सूर्याः सन्ति, अनेके सूर्याः सन्ति। ते सूरयः, ते सर्वे अपि सूर्याः। यत् परमं पदं विष्णोः सदा पश्यन्ति, सदा पश्यन्ति। अर्थात् तत्र सदा प्रकाशः भवत्येव, न कदापि अंधकारः भवति। सदा प्रकाशमानो यो लोकः स परम व्योम इति उच्यते। तद्धाम विष्णोः परमं पदं वर्तते। तस्मिन् परमे व्योमनि स परमात्मा निवसति। यो अस्याध्यक्षः परमे व्योमन् सो अंग वेद यदि वा न वेद। अस्मिन् विषये, अस्याः सृष्टेः उत्पत्ति विषये स एव किमपि ज्ञातुम् अर्हति। नान्यः कश्चित् ज्ञातुं शक्नोति, यतो हि कस्यचित् पार्श्वे तस्य ज्ञानं नासीत्। ततः पूर्वं न केऽपि उत्पन्नाः, तदानीं स एव परमात्मा आसीत्। अतएव स एव किमपि अस्मिन् विषये ज्ञातुम् अर्हति।
नान्यः कश्चित् किमपि ज्ञातुमर्हति। अतएव उक्तम सो अंगवेद यदि वा न वेद। यदि सो न जानाति तर्हि न कोऽपि जानाति, यदि जानाति स एव जानाति। अनेन उक्तानां नवसंशयानां उच्छेदः संजातः। अतएव अयं वादः संशय तदुच्छेदवाद इति उच्यते। इदानीं विषय संग्रहः क्रियते। अस्मिन् पाठे नासदीय सूक्ते अस्माभिः 10 वादानां विषये सद्सद्वादमारभ्य संशय तदुच्छेदवाद पर्यन्तम् अनेके विषयाः दार्शनिक पक्षमधिकृत्य पठिताः। अग्रिमे पाठे वयं नासदीय सूक्ते ये मंत्राः सन्ति तेषां मंत्राणाम् अध्ययनं करिष्यामः। जयतु संस्कृतं, जयतु भारत।